अमेयस्य स्थिता राधा श्रीश्च यस्यास्ति वक्षसि वृन्दावनविहारं तं श्रीकृष्णं हृदि चिन्तये लिखामि सहजानन्द स्वामी सर्वान् निजाश्रितान् नानादेशस्थितान् शिक्षा पत्रिं वृत्तालयस्थितः भ्रात्रो राम प्रतापेच्छा रामयोर्धर्मजन्मनोः यावयोध्या प्रसादाख्य रघुवीराभिधौ सुतौ मुकुन्दानन्दमुख्याश्च नैष्टिका ब्रह्मचारिणः गृहस्थाश्च मया राम भट्टाध्याये मदाश्रयः सधवा विधवा योषा याश्च मच्छिष्यतां गताः मुक्तानन्दादयो ये स्युः साधवश्चाखिला अपि स्वधर्मरक्षिका मे तैः सर्वैर्वाच्य सदाशिषः श्रीमन्नारायण स्मृत्या सहिताः शास्त्रसम्मताः एकाग्रेणेव मनसा पत्रिलेखः सहेतुकः अवधार्योऽयमखिलैः सर्वजीवहितावहः ये पालयन्ति मनुजः सच्छास्त्र प्रतिपादितान् सदाचारान् सदा तेऽत्र परत्र च महासुखाः तानुलङ्घ्यात्र वर्तन्ते ये तु स्वैरं कुबुद्धयः।